स्तोत्रं स्कन्दं वाच ऋणग्रस्तु ऋणान्तु ऋणमुक्ति कथं भवेत् ब्रह्मं वाचः वक्षेऽहं सर्वलोकानां हितार्थं हितकामदम् श्रीमदाङ्गारकस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप्छन्दः अंगारको देवता मम ऋणविमोचनार्थे जपे विनियोगः ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदक्षधराशुतः मंगलो भूमिपुत्रञ्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानं कृपाकरम् धर्मात्मजो कुजो भूमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगपहारकम् सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं ह्यः पठेत् प्रयत्पठेत् ऋणं न जायते तस्य धनं प्राप्नोत् संशयः अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विनाशयाः रक्तगन्धैश्च पुष्पैश्च धूपदीपपुरोदकैः मंगलं पूजयित्वा तु दीपं दत्वा तदन्तिके ऋणरेखप्रवक्तायम् अंगरेण तदाग्रतः तस्य प्रामाजये तस्य तु वामपादेन संशूषम् मूलमन्त्रः अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विमोचय एवं कृतेन सन्दोहो ऋणं हित्वा धनी भवेत् महतीं श्रियमाप्नोति व्यपरो धनदो यदा अर्घ्यम् अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विमोचय भूमिपुत्र महातेज स्वेदोद्भव पिनाकिनः ऋणरस्त्वा प्रपन्योऽस्मि गृहण्यर्घं नमोऽस्तु ते ప్రతిరోజు అంగారక స్తోత్రం పారాయణం చేసిన వారు విన్నవారు రుణ విముక్తులగుదురు.